श्री संकटमोचन हनुमान अष्टक। ततः स तुलसीदासः सस्मार रघुनंदन हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षण। धनुर्बाणधरो वीरः सीता लक्ष्मण संयुतः रामचंद्र सहायो मां किं करिष्यत्युयं मम। ओम हनुमानंजनी सूनो वायुपुत्रो महाबलः महालांगूल निक्षेपैर् निहताखिल राक्षसाः। श्रीराम हृदयानन्दं विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं। यया जीवितवानाद्य ता शक्तिं प्रकटिं कुरु येन लंकेश्वरो वीरो निशंकः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना। यया लंका प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु। रुद्रावतार भक्तार्ति विमोचन महाभुजा। कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम्। ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत संकटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं। धनुर्बाणधरो वीरः सीता लक्ष्मण संयुतः रामचंद्र सहायो मां किं करिष्यत्युयं मम। ओम हनुमानंजनी सूनो वायुपुत्रो महाबलः महालांगूल निक्षेपैर् निहताखिल राक्षसाः। श्रीराम हृदयानन्दं विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं। यया जीवितवानाद्य ता शक्तिं प्रकटिं कुरु येन लंकेश्वरो वीरो निशंकः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना। यया लंका प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु। रुद्रावतार भक्तार्ति विमोचन महाभुजा। कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम्। ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत संकटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं। धनुर्बाणधरो वीरः सीता लक्ष्मण संयुतः रामचंद्र सहायो मां किं करिष्यत्युयं मम। ओम हनुमानंजनी सूनो वायुपुत्रो महाबलः महालांगूल निक्षेपैर् निहताखिल राक्षसाः। श्रीराम हृदयानन्दं विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं।
यया जीवितवानाद्य ता शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम् ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत संकटात् ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीरामहृदयानन्दं विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम् ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत संकटात् ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीरामहृदयानन्दं विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम्
ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत संकटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं। धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीरामहृदयानन्दं विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं। यया जीवितवानाद्य ता शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना। यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु। रुद्रावतार भक्तार्ति विमोचन महाभुजा कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम्। ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत संकटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं। धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीरामहृदयानन्दं विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं। यया जीवितवानाद्य ता शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना। यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु। रुद्रावतार भक्तार्ति विमोचन महाभुजा कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम्। ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत संकटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं। धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीरामहृदयानन्दं विपत्तौ शरणं तव
लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुजा कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत संकटात् ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीरामहृदयानन्दं विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुजा कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत संकटात् ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीरामहृदयानन्दं विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुजा कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो
विनिर्मुक्तो लभते वाञ्छितफलम् ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत संकटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीरामहृदयानन्दं विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुजा कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम् ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत संकटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीरामहृदयानन्दं विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुजा कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम् ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत संकटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः
श्रीराम हृदयानंद विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत संकटात् ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीराम हृदयानन्दं विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत संकटात् ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीराम हृदयानन्दं विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम्
इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम्। ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत संकटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं। धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीरामहृदयानन्दं विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं। यया जीवितवानाद्य ता शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुजा। कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम्। ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत संकटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं। धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीरामहृदयानन्दं विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं। यया जीवितवानाद्य ता शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुजा। कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम्। ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत संकटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं। धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः
महालांगूल निक्षेपैर निहताखिल राक्षसाः श्रीराम हृदयानन्दं विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत संकटात्।